सर्वेभ्यः नमो नमः, सुप्रभातं च। विजयदशम्याः शुभाशयाश्च। अद्य ये विद्यारम्भं कुर्वन्ति तेषां कृतेपि शुभाशयाः। अद्य वयं भरतमुनेः नाट्यशास्त्रस्य पूर्वरङ्गविधानं नाम पञ्चमो अध्यायः शृणुमः। भरतस्य वचः श्रुत्वा नाट्यसन्धानकारणं पुनरेवाब्रुवन् वाक्यं ऋषयो हृष्टमानसाः। यथा नाट्यस्य वै जन्म जर्जरस्य च सम्भवः, विघ्नानां शमनं चैव देवतानां च पूजनं, तदस्माभिः श्रुतं सर्वं गृहीत्वा चावधारितं। निखिलेन यथा तत्त्वम् इच्छामो वेदितुं पुनः, पूर्वरङ्गं महातेजः सर्वलक्षणसंयुतं, यथा बुद्ध्या महे ब्रह्मं तथा व्याख्यातुमर्हसि। तेषां तु वचनं श्रुत्वा मुनीनां भरतो मुनिः प्रत्युवाच पुनर्वाक्यं पूर्वरङ्गविधिं प्रति। पूर्वरङ्गं महाभागा गततो मे निबोधत, पादभागाः कलाश्चैव परिवर्तास्तथैव च, यस्माद्रङ्गे प्रयुज्यन्ते पूर्वमेव प्रयोक्तृभिः। पूर्वरङ्गो ह्ययं तस्मात् विज्ञेयो द्विजसत्तमाः। अस्याङ्गानि तु कार्याणि यथा वदनु पूर्वशः, तन्द्रीभाण्डसमायोगैः पाठ्ययोगैः कृतानि तु। प्रत्याहारोऽवतरणं तथा ह्यारम्भ एव च, आश्रावणा वक्त्रपाणिस्तथा च परिघट्टना, सङ्घोडना ततः कार्या मार्गासारितमेव च, ज्येष्ठमध्यकनिष्ठानि तथैवासारितानि च। एतानि तु बहिर्गीतान्यन्तर्यवनिकागतैः प्रयोक्तृभिः प्रयोज्यानि तन्द्रीभाण्डकृतानि च। ततः सर्वैस्तु कुतपैः संयुक्तानीह कारयेत्, विघट्य वै यवनिकां नृत्तपाठ्यकृतानि तु। गीतानां मद्रगादीनां योज्यमेकं तु गीतकं, वर्धमानमथापीह ताण्डवं यत्र युज्यते, ततश्चोत्थापनं कार्यं परिवर्तनमेव च। नान्दी शुष्कावकृष्टा च रङ्गद्वारं तथैव च, चारी चैव ततः कार्या महाचारी तथैव च, त्रिगं प्ररोचना चैव पूर्वरङ्गे भवन्ति हि। एतान्यङ्गानि कार्याणि पूर्वरङ्गविधौ द्विजाः, एतेषां लक्षणमहं व्याख्यास्यामि। पाठकाः पूर्वमेव तु रङ्गेऽस्मिन् तस्मादुत्थापनं स्मृतं, यस्माच्च लोकपालानां परिवृत्य च दुर्दिशं, वन्दनानि प्रकुर्वन्ति तस्माच्च परिवर्तनम्, आशीर्वचनसंयुक्ता नित्यं यस्मात्
शृङ्गारमतो ज्ञेयं वा गङ्गाभिनयात्मकम् शृङ्गारस्य प्रचरणात् चारी सम्परिकीर्तिता रौद्रप्रचरणाच्चापि महाचारीति कीर्तिता विदूषकः सूत्रधारस्तथा वै यत्र कुर्वन्ति सङ्कल्पं तच्चापि त्रिगतं मतम् उपक्षेपेण काव्यस्य हेतुयुक्तिसमाश्रया सिद्धेनामन्त्रणायाप्तु विज्ञेया सा प्ररोचना अधः परं प्रवक्ष्यामि ह्याश्रावणविधिक्रियां बहिर्गीतविधौ सम्यक् उत्पत्तिं कारणं तथा चित्रदक्षिणवृत्तौ तु सप्तरूपे प्रवर्तिते सोपोहने स निर्गीते देवस्तुत्यभिनन्दिते नारदाद्यैस्तु गन्धर्वैः सभायां देवदानवाः उद्गीतं श्राविताः सम्यक् लयतालसमन्वितं तच्छ्रुत्वा तु सुखं गानं देवस्तुत्यभिनन्दितम् अभवन् क्षुभिताः सर्वे मात्सर्यात् दैत्यराक्षसाः सम्प्रधार्यत्ततोऽन्योन्यम् इत्यवोचन्नवस्थिताः निर्गीतं तु सवादित्रम् इदं गृह्णीमहे वयम् सप्तरूपेण सन्तुष्टा देवाः कर्मानुकीर्तनात् वयं गृह्णीम निर्गीतं तुष्यामोऽत्रैव सर्वदा ये तत्र तुष्टा दैत्यास्तु साधयन्ति पुनः पुनः रुष्टाश्चापि ततो देवाः प्रत्यभाषन्त नारदम् एते तुष्यन्ति निर्गीते दानवासः राक्षसैः प्रणश्यतु प्रयोगोऽयं कथं वै मन्यते भवान् देवानां वचनं श्रुत्वा नारदो वाक्यमब्रवीत् धातुवाद्याश्रयकृतं निर्गीतं मा प्रणश्यतु किन्तु पोहनसंयुक्तं धातुवाद्यविभूषितं भविष्यतीदं निर्गीतं सप्तरूपविधानतः निर्गीतेनावबद्धाश्च दैत्यदानवराक्षसाः न क्षोभं न विघातं च करिष्यन्तीह तोषिताः एवं निर्गीतमेतत्तु दैत्यानां स्पर्धया द्विजाः देवानां बहुमानेन बहिर्गीतमिति स्मृतं धातुभिश्चित्रवीणायां गुरुलघ्वक्षरान्वितं वर्णालङ्कारसंयुक्तं प्रयोक्तव्यं बुधैरथा निर्गीतं गीयते यस्मात् अपदं वर्णयोजनात् असूयया च देवानां बहिर्गीतमिति स्मृतं निर्गीतं यन्मया प्रोक्तं सप्तरूपसमन्वितम् उद्धापनादिकं यच्च तस्य कारणमुच्यते प्रत्याहारे यातु धानाः प्रीयन्ते सह पन्नगैः तुष्यन्त्यप्सरसस्तत्र कृतेवतरणे द्विजाः तुष्यन्त्यपि च गन्धर्वा आरम्भे सम्प्रयोजिते आश्रावणायां युक्तायां दैत्यास्तुष्यन्ति नित्यशः वक्त्रपाणौ कृते चैव नित्यं तुष्यन्ति दानवाः परिघट्टनया तुष्टा युक्तया राक्षसां गणाः सङ्घोडनाक्रियायां तु तुष्यन्त्यपि च गुह्यकाः मार्गासारितमासाद्य प्रीता यक्षा भवन्ति गीतकेषु प्रयुक्तेषु देवास्तुष्यन्ति नित्यशः वर्धमाने प्रयुक्ते तु रुद्रस्तुष्यति सानुगः तथा चोत्थापने युक्ते ब्रह्मा तुष्टो भवेदिह तुष्यन्ति लोकपालाश्च प्रयुक्ते परिवर्तने नान्ति प्रयोगे धकृते प्रीतो भवति चन्द्रमाः युक्तायामवकृष्टायां प्रीता नागा भवन्ति तथा शुष्कावकृष्टायां प्रीतः पितृगणो भवेत् रङ्गद्वारे प्रयुक्ते तु विष्णुः प्रीतो भवेदिह जर्जरस्य प्रयोगे तु तुष्टा विघ्नविनायकाः तथा
तथाचार्यां प्रयुक्तायाम् उमा तुष्टा भवेदिह। महाचार्यां प्रयुक्तायां तुष्टो भूतगणो भवेत्। आश्रावणादिचार्यन्तम् एतद्देवतपूजनम् पूर्वरङ्गे मया ख्यातं तथा चाङ्गविकल्पनम्। येन तुष्यति यो देवो यस्य यन्मनसः प्रियं तत्तदा पूर्वरङ्गे तु मया प्रोक्तं द्विजोत्तमाः। सर्वदेवतपूजार्हं सर्वदेवतपूजनं धर्म्यं यशस्यमायुष्यं पूर्वरङ्गप्रवर्तनं। दैत्यदानवतुष्ट्यर्थं सर्वेषां च दिवौकसां निर्गीतानि सगीतानि पूर्वरङ्गकृतानि तु। निर्गीतानां सगीतानां वर्धमानस्य चैव हि ध्रुवाविधाने वक्ष्यामि लक्षणं कर्म चैव हि। प्रयुज्य गीतकविधिं वर्धमानमथापि च गीतकान्ते ततश्चापि कार्याह्युत्थापनी ध्रुवा। आदौ द्वे च चतुर्थं चाप्यष्टमैकादशे तथा गुर्वक्षराणि जानीयात् पादे ह्येकादशाक्षरे। चतुष्पादा भवेत् सा तु चतुरश्रा तथैव च चतुर्भिः सन्निपातैश्च त्रिलया त्रियतिस्तथा। परिवर्ताश्च चत्वारः पाणयस्त्रय एव च जात्या चैव हि विश्लोकस्तांश्च तालेन योजयेत्। शम्या तु द्विकला कार्या तालो द्विकल एव च पुनश्चैककला शम्या सन्निपातः कलात्रयम्। एवमष्टकलः कार्या सन्निपातो विचक्षणैः पूर्वं स्थितलयः कार्यः परिवर्तो विचक्षणैः। तृतीये सन्निपाते तु तस्य भाण्डे ग्रहो भवेत्। एकस्मिन् परिवर्ते तु गते प्राप्ते द्वितीयके कार्यं मध्यालये तज्ञैः सूत्रधारप्रवेशनं। पुष्पाञ्जलिं समादाय रक्षामङ्गलसंस्कृतं। शुद्धवस्त्रासु मनसस्तथा चाद्भुतदृष्टयः स्थानं तु वैष्णवं कृत्वा सौष्ठवाङ्गपुरस्कृतं। दीक्षिताशु च यश्चैव प्रविशेयुः समं त्रयः भृङ्गारजर्जरधरौ भवेतां पारिपार्श्विकौ। मध्ये तु सूत्रभृत्ताभ्यां व्रतः पञ्चपदीं व्रजेत्। पदानि पञ्च गच्छेयुर्ब्रह्मणो यच्च निश्चया। सूचीं वामपदं दद्यात् विक्षेपं दक्षिणेन च। त्रितालान्तरविष्कम्भम् उत्क्षिपेच्चरणं शनैः। पार्श्वस्थानोद्धितं चैव तन्मध्ये पातयेत् पुनः। एवं विष्णुपतिं कृत्वा सूत्रधारः सहेतरः सूचिवामपदं दद्यात् विक्षेपं दक्षिणेन च। पुष्पाञ्जल्यप्रवर्गश्च कार्यो ब्रह्मेधमण्डले। रङ्गपीठस्य मध्ये तु स्वयं ब्रह्मा प्रतिष्ठितः। ततः ललितेर्हस्ते अभिवन्द्यः पितामहः। वन्दनान्यथ कार्याणि त्रीणि हस्तेन भूतले। कालप्रकर्षहेतोश्च पादानां प्रविभागतः। सूत्रधारप्रवेशाद्यो अभिनयानुगः। द्वितीयपरिवर्तस्तु कार्यो मध्यलयाश्रितः। ततः परं तृतीये तु मण्डलस्य प्रदक्षिणं भवेदाचमनं चैव जर्जरग्रहणं तथा। उद्धाय मण्डलात्तूर्णं दक्षिणं पादमुद्धरेत्। वेधं तेनैव कुर्वीत विक्षेपं वामकेन च। पुनश्च दक्षिणं पादं पार्श्वसंस्थं समुद्धरेत्। ततश्च वामवेधस्तु विक्षेपो दक्षिणस्य च। इत्यनेन प्रकारेण सम्यक् कृत्वा प्रदक्षिणं
भृङ्गारभृतमाहूय शौचं चापि समाचरेत्। यथा न्यायं तु कर्तव्या तेन ह्याचमनक्रिया। आत्मप्रोक्षणमेवाभिः कर्तव्यं तु यथाक्रमम्। प्रयत्कृतशौचेन सूत्रधारेण यत्नतः सन्निपातसमं ग्राह्यो जर्जरो विघ्नजर्जरः। प्रदक्षिणाद्यो विज्ञेयो जर्जरग्रहणान्तकः। तृतीयः परिवर्तस्तु विज्ञेयो वै द्रुते लये। गृहीत्वा जर्जरं त्वष्टौ कलाजप्यं प्रयोजयेत्। वामद्वेधं ततः कुर्यात् विक्षेपो दक्षिणस्य च। जर्जरत् ततः पञ्चपदीं चैव गच्छेत्तु कुतपोन्मुखः। वामवेधस्तु तत्रापि विक्षेपो दक्षिणस्य च। जर्जरग्रहणाद्यूयं कुतपाभिगमान्तकः। चतुर्थः परिवर्तस्तु कार्यो द्रुतलये पुनः। करपादनिपातास्तु भवन्त्यत्र तु षोडश। तिस्रे तु द्वादशपदा भवन्ति करपादयोः। वन्दनान्यथ कार्याणि त्रीणि हस्तेन भूतले। आत्मप्रोक्षणमद्भिश्च त्रिस्रेणैव विधीयते। एवमुत्थापनं कार्यं ततश्च परिवर्तनं। चतुरश्रं लये मध्ये सन्निपातैरथाष्टभिः। यस्यां लघूनि सर्वाणि केवलं नैधनं गुरु। भवेदति च गत्यां तु साध्रुवा परिवर्तने। वार्तिकेन तु मार्गेण वाद्येनानुगतेन च। ललितैः पादविन्यासैर्वन्द्या देवा यथादिशम्। द्विकलं पादपतनं पादचार्यं गतं भवेत्। वामपादेन वेधस्तु कर्तव्यो नृत्ययोक्त्रभिः। द्वितालान्तरविष्कम्भो विक्षेपो दक्षिणस्य च। ततः पञ्चपदीं गच्छेत् अतिक्रान्तैः पदैरथा। ततोऽभिवादनं कुर्यात् देवतानां यथादिशम्। वन्देत प्रथमं पूर्वां दिशं शक्राधिदेवतां। द्वितीयां दक्षिणामाशां वन्देत यमदेवतां। वन्देत पश्चिमामाशां ततो वरुणदेवतां। चतुर्थीमुत्तरामाशां वन्देत धनदाश्रयां। दिशां तु वन्दनं कृत्वा वामवेधं प्रयोजयेत्। दक्षिणेन च कर्तव्यं विक्षेपपरिवर्तनम्। प्राङ्मुखस्तु ततः कुर्यात् पुरुषस्त्री नपुंसकैः। त्रिपद्या सूत्रभृद्रुद्र ब्रह्मोपेन्द्राभिवादनम्। दक्षिणं तु पदं पुंसो वामं स्त्रीपदमुच्यते। पुनर्दक्षिणमेव स्याम् अभ्युत्क्षिप्तं नपुंसकम्। वन्देत पौरुषेणेशं स्त्रीपदेन जनार्दनं। नपुंसकपदेनापि तदैवाम्बुजसम्भवम्। परिवर्तनमेवं स्यात् तस्यान्ते प्रविशेत्ततः। चतुर्थकारः पुष्पाणि प्रगृह्य विधिपूर्वकम्। यथावत्तेन कर्तव्यं पूजनं जर्जरस्य तु। कुतपस्य च सर्वस्य सूत्रधारस्य चैव हि। तस्य भाण्डसमः कार्यस्तज्ञैर्गतिपरिक्रमः। न तत्र गानं कर्तव्यं तत्र स्तोभक्रिया भवेत्। चतुर्थकारः पूजां तु सकृत्वान्तर्हितो भवेत्। ततो गेयावकृष्टा तु चतुरश्रा स्थिता ध्रुवा। गुरुप्राया तु सा कार्या तथा चैवावपाणिका। स्थायिवर्णाश्रयोपेता कलाष्टकविनिर्मिता।
चतुर्थं पञ्चमं चैव सप्तमं चाष्टमं तथा लघूनिपादे पङ्क्त्यां तु सावकृष्टा ध्रुवा स्मृता। सूत्रधारः पठेत् तत्र मध्यमं स्वरमाश्रितः नाम्नीं पदैर्द्वादशभिरष्टभिर्वाप्यलङ्कृताम्। नमोऽस्तु सर्वदेवेभ्यो द्विजादिभ्यः शुभं तथा जितं सोमेन वैराज्ञा शिवं गोब्राह्मणाय च ब्रह्मोत्तरं तथैवास्तु हदा ब्रह्मद्विषस्तथा प्रशास्त्विमा महाराजः पृथिवीं च ससागरां राष्ट्रं प्रवर्धतां चैव रङ्गस्याश समृद्ध्यतु प्रेक्षाकर्तुर्महान् धर्मो भवतु ब्रह्मभावितः काव्यकर्तुश्चास्तु धर्मश्चापि प्रवर्धताम् इज्यया चानया नित्यं प्रीयन्तां देवता इति नाम्नी पदान्तरेष्वेषु ह्येवमस्त्विति नित्यशः वदेतां सम्यगुक्ताभिर्वाक्भिस्तौ पारिपार्श्विकौ एवं नाम्नी विधातव्या यथा वल्लक्षणान्विता ततः शुष्कावकृष्टा स्यात् जर्जरश्लोकदर्शिका। इति भरतमुनेः नाट्यशास्त्रे पूर्वरङ्गविधानं नाम पञ्चमो अध्याये प्रथमभागः। धन्यवादः।